ॐ शन्नो मित्रः शं वरुणः शन्नो बृहस्पतिः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। चारणं कुर्मः। प्रथममन्त्रतः पुरमेकादशद्वारम् पुरमेकादशद्वारम् अजस्यावक्रचेतसः अजस्यावक्रचेतसः अनुष्ठाय न शोचति अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते विमुक्तश्च विमुच्यते एतद्वै तत् एतद्वै तत् हंसः शुचिषत्वसुरन्तरिक्षसत् हंसशुचिषत्वसुरन्तरिक्षसत् होता वेदिषदतिथिर्दुरोणसत् होतावेदिषदतिथिर्दुरोणसत् दृषद्वर्षत्रितसद्व्योमसत् नृषद्वर्षत्सदसद्व्योमसत् अब्जागोचारितजा अद्रिजार्तं बृहत् अब्जा भोजा ऋतजा अद्रिजा ऋतं बृहत्। आदौ अस्माभिः मन्त्रस्य विवेचनसमये दृष्टं यत् उक्तं पुरमिव पुरं शरीरं शरीरस्य कृते
पुरमिव पुरम् इति उक्तम्। शरीर रूपम् एतत् पुरं पश्यामः चेत् एतस्मिन् पुरे प्राणनादिक्रिया अस्ति। प्राणाः अर्थात एषा क्रिया यदा भवति तदा प्राणाः बहिः आगत्य न तिष्ठन्ति, अपितु अनुक्षणं तथा अन्तः प्रविशन्ति यथा कश्चन अन्तस्तात् कर्षणं करोति। अस्माकं सर्वेषाम् अनुभवः यदा प्राणान् स्वीकुर्मः, स्वीकरण समये प्राणाः आगत्य मुखे तिष्ठन्ति इति नास्ति, नासिकायाः पुरतः तिष्ठन्ति इति नास्ति, नासिकया अनुक्षणं प्रविशन्ति। इत्युक्ते ये प्राणायामं कुर्वन्ति तेषां प्रत्यक्षम् अनुभवः अस्ति। स्पेशली सूचना दातव्या भवति। श्वासं स्वीकुर्मः, श्वासं त्यजामः, अर्थात इनहेल इत्यादिकं कर्तुं सूचना दीयते, तदा स्वीक्रियते। तमेव अंशम् इदानीं विचारणीयः सः एव अंशः। प्राणाः अनुक्षणम् अन्तः प्रविशन्ति, न तु बहिरेव तिष्ठन्ति इति। यदि अन्तः प्रविश्य तिष्ठेत् उत एकादश द्वाराणि सन्ति, केनचित् द्वारेण बहिर्गच्छेत्। यथा गृहेषु गवाक्षादीनां निर्माणं क्रियते, किमर्थम्? वायुः प्रविश्य अपरमार्गद्वारा गच्छति, तेन वायोः आवागमनेन अन्तः मध्ये प्रकोष्ठे उत्तमं वातावरणं तिष्ठति। अतः तदर्थम् एयर पास दीयते। अत्र तु एतस्मिन् शरीरे एयर पास निमित्तं कति द्वाराणि सन्ति? यथा गृहेषु वायुः प्रविश्य अन्यद्वारेण गच्छति, तथैव एतस्मिन् गृहेपि नगरेपि वायुः प्रविश्य अन्यद्वारद्वारा गच्छेत्, परन्तु तथा न भवति। अथवा न गच्छेत्, तथापि न भवति। अन्तः प्रविश्य तिष्ठेत् उत एकादश द्वाराणि सन्ति, येन केनचित् अपि द्वारेण बहिः गच्छेत्, एवं चेत् किं भवेत्? परं तथा न भवति। एवं चेत् तादृशी का शक्तिः अन्तः वर्तते या एवं सुष्ठु सञ्चालनं करोति? यः वायुः मुखात् बहिरागच्छति तत् प्राणवायुः इति उच्यते। इत्युक्ते हृदय प्रदेशतः उपरि गमनं करोति, मुखात् बहिरागच्छति, तदेव उच्यते प्राणवायुः। यः वायुः बहिष्टात् अर्थात मुखतः अन्तः प्रविशति, बहिष्टात् अन्तः प्रविशति, सः अपानः इति उच्यते। प्राणः अपानः। तो द्वयोः सन्धिः यत्र वर्तते, इत्युक्ते प्राणवायुः यस्मात् उपरि बहिर्गच्छति मुखदेशतः, पुनः अपानवायुः मुखात् यत्र अन्तः आगच्छति तत्र तदस्ति द्वयोः सन्धिस्थानं। सन्धिस्थानं किमस्ति? हृदयमेव सन्धिस्थानम् अस्ति। अतः द्वयोः सन्धि यत्र वर्तते तत्र कोऽपि उपविष्टः अस्ति, यः प्राणान् बहिः शक्त्या बलेन प्रक्षिपति, तथा अपानं पुनः अन्तः
आकर्षते स्वीकरोति इत्यर्थः। इत्येतत् विचारयामश्चेत् शरीरस्य सञ्चालकः कः इति ज्ञायेत। अर्थात शरीरस्य सञ्चालकः कश्चन ज्ञायेत। यतो हि प्राणापानयोः व्यापारः सुष्ठु प्रचलति सर्वेषां, तदा प्राणापानयोः व्यापारं दृष्ट्वा एव उच्यते अयं जीवति अथवा एषा जीवति इति। गतिः स्थगिता चेत् दिवंगतः मृतः इति उच्यते। एवं चैतन्यगत ज्ञान शक्तेः क्रियाशक्तेश्च अभिव्यक्ति द्वारा वयं निर्धारणं कुर्मः अयं जीवितो वा मृतः इति। जड़चेतनयोः विभागमपि एतदाधारेणेव कुर्मः। यत्र प्राणन क्रिया प्रचलति तत्र जीवः अस्ति इति उच्यते। यत्र प्राणन क्रिया नास्ति जीवः नास्ति। अतः वृक्षेषु अपि प्राणन क्रिया इति सिद्ध्यते। तस्मात् वृक्षेषु अपि जीवाः सन्ति इति वयं वदामः। एवं जड़ चेतनयोः अपि विभागः एतदाधारेणैव क्रियते। पाषाणं जड़म, यह मनुष्यः अस्ति तं मनुष्यं च चेतनम् इति वदामः। चैतन्यस्य सत्ता तु यद्यपि पाषाणे अपि वर्तते। चैतन्यस्य सत्ता कुत्र नास्ति? चैतन्यं तु सर्वव्यापकं सर्वत्र अस्ति। अतः सर्वत्र चैतन्यस्य सत्ता अस्ति, तथापि चैतन्यस्य प्रतिफलनं सर्वत्र न भवति। यत्र अंतःकरणमस्ति सूक्ष्मदेहः तत्र एव चैतन्यस्य प्रतिफलनं भवति। उदाहरणं यथा विद्युत्, विद्युतः अभिव्यक्तिः दीपादिषु भवति, परन्तु तंत्री यदा वर्तते तंत्रीषु अपि विद्युत् भवति खलु, परन्तु तत्र विद्युतः अभिव्यक्तिः नास्ति। तंत्रीं पश्यामः परन्तु विद्युत् अस्ति वा नास्ति वा इति वक्तुं न शक्यते। परन्तु पिञ्जं यदा नुन्मः, दीपः वा यन्त्रं वा व्यजनं वा यदा चालयामः तदा विद्युत् वर्तते इति वयम् अवगच्छामः। तद्वत् एतत् ब्रह्म अपि चेतनमपि यद्यपि सर्वत्र वर्तते तथापि तस्य अभिव्यक्तिः सर्वत्र न भवति। वर्तते सर्वत्र, अभिव्यक्तिः सर्वत्र न भवति। यद्यपि चेतनस्य सत्ता सर्वत्र वर्तते तथापि यत्र बुद्धि प्राणयोः संयोगः भवति तत्रैव भवति। इत्युक्ते अभिव्यक्तिः बुद्धौ ज्ञान शक्तेः अभिव्यक्तिः, प्राणे क्रियाशक्तेः अभिव्यक्तिः। अत्र बुद्धि प्राणयोः संयोगः इत्युक्ते बुद्धौ ज्ञान शक्तेः अभिव्यक्तिः तथैव प्राणे क्रियाशक्तेः अभिव्यक्तिः इति। क्रियाशक्तेः अभिव्यक्तिः पूर्वं भवति, प्राणस्य अभिव्यक्तिः पूर्वं भवति, क्रियाशक्तेः अभिव्यक्तिः पूर्वं, ज्ञानशक्तेः अनन्तरम् इति। तस्मात् शरीरे प्राणस्य प्राधान्यता। तद्विना कार्यं न प्रचलति। इदानीं प्रकृतम् एतस्मिन् तृतीये मंत्रे तद विषये एव निरूपणं श्रुतिः करोति यमराजमुखेन। यः अन्तः उपविश्य प्राणापानयोः संचालनं करोति
तस्य एव वर्णनम्। भाष्ये संगतेः एकं वाक्यमस्ति। प्रथमं वाक्यं पश्यामः। आत्मनः स्वरूपाधिगमे लिङ्गमुच्यते। आत्मनः स्वरूपाधिगमे लिङ्गमुच्यते। आत्मनः स्वरूपाधिगमे, आत्मनः स्वरूपस्य अधिगमः प्राप्तिः कथं भवति, ज्ञानं बोधः कथं भवति, तस्य लिंगम उच्यते। लिंगम अर्थात सांकेतिकम, संकेतः। मंत्रम् उच्चारयामः। ऊर्ध्वं प्राणमुन्नयति, ऊर्ध्वं प्राणमुन्नयति। अपानं प्रत्यगस्यति, अपानं प्रत्यगस्यति। मध्ये वामनमासीनं, मध्ये वामनमासीनं। विश्वे देवा उपासते, विश्वे देवा उपासते। ऊर्ध्वं प्राणमुन्नयति। अपानं अपानं प्रत्यगस्यति। मध्ये वामनमासीनं। विश्वे देवा उपासते। ऊर्ध्वं प्राणम उन्नयति, अपानं प्रत्यक अस्यति, मध्ये वामनम आसीनं, विश्वे देवाः उपासते। अन्वयः अपि प्राणम ऊर्ध्वमुन्नयति। अत्र कर्तृपदस्य अध्याहारः करणीयः। यः प्राणम ऊर्ध्वम् उन्नयति, अपानं प्रत्यक अस्यति, तं मध्ये आसीनं वामनम्, विश्वे देवाः उपासते इति अन्वयक्रमः। यः यः इत्युक्ते प्राणवृत्तेः संचारकर्ता यः, अथवा वामनः। तं वामनमासीनम् इति अग्रे उच्यते। वामनः प्राणं, प्राणम् इत्युक्ते प्राणवृत्तिः, प्राणवृत्तिम्। ऊर्ध्वम् अर्थात ऊपरी, उन्नयति, उन्नयति अर्थात उत्क्षिपति, क्षिपति। अपानम, अपान वृत्तिम, प्रत्यक, प्रत्यक इत्युक्ते अधः अस्यति, अस्य क्षेपणे धातु अस्ति, क्षिपति। तम इत्युक्ते प्राणापान संचालकम, यहाँ प्राणापान से संचारं करो, प्राणापानयोः संचारं करोति सः वामनः, तं वामनं। मध्ये, मध्ये इत्युक्ते एतस्मिन् पुरे नगरे, पूर्वमेदुक्तम् एकादश द्वारं पुरं, तस्मिन् पुरे मध्ये यः नगरस्वामी, पुरस्वामी वर्तते सः वामनः। तस्मिन् हृत्पुण्डरीकाकाशे, मध्ये इत्युक्ते हृत्पुण्डरीकाकाशे, आसीनं तिष्ठन्तम्। वामनम् अर्थात आत्मानं। विश्वे, विश्वे अर्थात अखिलाः, अखिल सर्वे इति, विश्वे सर्वे। देवाः, देवा अर्थात चक्षुरादीनि इंद्रियाणि सन्ति, अर्थात चक्षुरादयः इति। उपासते पूजयन्ति, उपासते बहुवचनमस्ति, उपासते पूजयन्ति अर्थात बलिमाहरन्ति, तस्य कृते एव
ते सर्वे प्रयत्नपूर्वकं सर्वाणि कार्याणि कुर्वन्ति। अर्थात जलतः आरभ्य चायं कॉफी भोजनं सर्वं तद् आनयनं तस्य धनं यत्किमपि वस्त्रं सर्वमपि तस्य कृते एव कुर्वन्ति। सर्वः अपि व्यवहारः तस्य कृते एव वर्तते। तेषाम् इन्द्रियादीनां किमपि पश्यति चेत् तस्य कृते एव पश्यति। इत्युक्ते दृष्ट्वा उपहारम् आनयति, एकैकम् उपहारं पश्यतु चित्ररूपं। चक्षुरिन्द्रियम् उपहारं ददाति, श्रोत्रेन्द्रियं वदति एतद् उपहारं स्वीकरोतु, त्वगिन्द्रियं वदति एतद् उपहारं स्वीकरोतु, पश्यतु कथं कोमलम् अस्ति एतत्। एवमेव घ्राणेन्द्रियं वदति आहा पश्यतु कियत् सम्यक् सुगन्धः अस्ति, कियान् सुगन्धः अस्ति इति। एवम् एकैकम् इन्द्रियं तस्य कृते एव। मनः किं वदति, सर्वम् अहमेव आनीतवान् अस्मि, एतेषाम् उपयोगं कृत्वा अहमेव आनीतवान् अस्मि। बुद्धि वदति सत्यमस्ति, मां विना किमपि न भवति, अहमेव एतेषां सर्वेषां सञ्चालिका अस्मि, कर्त्री अस्मि इति। एवं कृत्वा तस्य एव, अर्थात यः राज्ञः तस्य एव सर्वाणि इन्द्रियाणि अहर्निशं सेवां कुर्वन्ति। तदेव अस्ति विश्वे देवाः अखिलानि इन्द्रियाणि उपासन्ते इति। भाष्यं पश्यामः। ऊर्ध्वं हृदयात् ऊर्ध्वं हृदयात् प्राणं प्राणवृत्तिं वायुं प्राणवृत्तिं वायुं उन्नयति ऊर्ध्वं गमयति उन्नयति ऊर्ध्वं गमयति तथा अपानं तथा अपानं प्रत्यग् अधः अस्यति क्षिपति। क्षिपति यः इति वाक्यशेषः यः इति तं मध्ये हृदयपुण्डरीकाकाशे तं मध्ये हृदयपुण्डरीकाकाशे आसीनं बुद्धौ अभिव्यक्तम् अभिव्यक्तम् एकमेव पदमस्ति। आसीनं बुद्धौ अभिव्यक्तविज्ञानप्रकाशम् आसीनं वामनं संभजनीयम् विश्वे सर्वे देवाः चक्षुरादयः विश्वे प्राणाः प्राणाः रूपादिविज्ञानं बलिम् उपाहरन्तः विषः इव राजानम् उपासते तादर्थ्येन अनुपतव्यापाराः भवन्ति इत्यर्थः। यदर्थाः यत्प्रयुक्ताश्च सर्वे वायुकरणव्यापाराः सः अन्यः सिद्धः इति वाक्यार्थः। ऊर्ध्वम् ऊर्ध्वम् अर्थात हृदयात् ऊर्ध्वम् ऊर्ध्वमिति उच्यते। कुतः ऊर्ध्वम्? हृदयात् ऊर्ध्वम्। प्राणम् अर्थात प्राणवृत्तिं प्राणक्रिया। तत्र पञ्चप्राणाः सन्ति।
प्राणः अपानः व्यानः उदानः समानः इत्यादयः एते सन्ति प्राणाः सन्ति खलु। अतः एतेषु हृदयात् ऊर्ध्वं यत् प्राणनम् अस्ति, या प्राणनक्रिया अस्ति, सः प्राणः इति। प्राणं नाम प्राणवृत्तिं, प्राणः अर्थात् प्राणवृत्ति, अत्र द्वितीयान्तम् अस्ति, उन्नयति इति क्रियापदं, तस्मात् कारणात् अतः प्राणवृत्तिं, प्राणं प्राणवृत्तिम् इत्युक्ते वायुः, वायुः नाम प्राणवायुः इत्यर्थः। तं तां प्राणवृत्तिं तं वायुमिति उन्नयति, ऊर्ध्वं गमयति, अर्थात हृदयात् प्राणवृत्तिं, प्राणं प्राणवायुं हृदयात् ऊर्ध्वं गमयति। गमयति इत्युक्ते णिच् अस्ति, णिच् प्रेरणे, प्रेरणायाम् अस्ति। गच्छति गमयति, करोति कारयति, भुङ्क्ते भोजयति, एवं गमयति। गमयति अर्थात स्वशक्त्या उपरि प्रेषयति, क्षिपति इत्यर्थः। यथा प्राणं तथैव अपानमपि तदपि क्षिपति, तथा अपानम्, अपानम् अर्थात अपानवृत्तिम्, अपानवायुम् अधः, अधः इत्युक्ते उपरिष्टात् अधः। प्राणः यदा हृदयात् उपरि इति प्राणः उक्तः, मुखात् हृदयपर्यन्तं यदा नीयते तदा, अथवा अपानम् इति अधो वायुः अपि अपानं भवति। यदा अधस्तात् वायुः निष्कास्यते तदपि अपानमेव अस्ति। यदा अपानं निष्कासयति तदा तदानीमपि मध्यभागतः अन्तः अधः एव तस्य प्रवेशः भवति। परन्तु अत्र तु अन्यवायूनां विषये उल्लेखः नास्ति, यतोहि अन्यवायूनां कार्यम् अन्यदस्ति। अत्र प्राणापानं यदुच्यते तद् श्वासोच्छ्वास प्रक्रिया इति, श्वासोच्छ्वासार्थमेव प्राणापानयोः उल्लेखः अस्ति। अतः अपानं प्रत्यक्, प्रत्यक् इत्युक्ते अधः, अधः अस्यति, क्षिपति। यः इति वाक्यशेषः, कः क्षिपति इति, यः क्षिपति, यः कश्चन, अर्थात यः प्राणं हृदयात् ऊर्ध्वम् उन्नयति गमयति, तथा अपानं प्रत्यक् अधः अस्यति इति पूर्णं वाक्यं भवति। इदानीं यः एतत् करोति तम्, मध्ये, मध्ये इत्युक्ते हृदय पुण्डरीकाकाशे। अत्र किम् उक्तमस्ति? प्राणनं, प्राणम् अनन्तरम् अपानं, द्वयोः सन्धिस्थानम् इत्युक्ते प्राणः यस्मात् उपरि गच्छति तत् स्थानम्, अपानमपि तत्रैव, अपानः अपि तत्रैव आगच्छति, तत्र प्राप्यते। अतः प्राणापानयोः अपि यस्मात् गमनागमनं भवति, निर्गमनम् आगमनं भवति, अथवा यः द्वयोः व्यापारं करोति, क्षेपणं करोति अथवा कर्षणं करोति, तदेव अस्ति मध्यस्थानं। तद् मध्यस्थानं किमस्ति? हृदय पुण्डरीकाकाशः एव मध्यस्थानम् अस्ति। अतः मध्ये हृदय पुण्डरीकाकाशे, हृदये, अस्माभिः पूर्वं बहुवारं पठितं विचारितं, हृदये रिक्तस्थानं किञ्चित् भवति, तदेव उच्यते हृदयाकाशः। अंगुष्ठमात्रं स्थानं, तस्मिन् एव हृदयाकाशे परमात्मा, यतोहि यद्यपि सर्वत्र अस्ति परन्तु तत्र तस्मिन् आकाशे विशिष्य
परमात्मनः एव उपलब्धिः, न तु अस्थिपिञ्जराणां पञ्जराणाम् अन्येषां किमपि मांसमेदिनां मेदानाम्। अतः तत्र केवलं तस्मिन् आकाशे, तत्र आकाशः इत्युक्ते तस्मिन् स्थाने रिक्ते स्थाने परमात्मनः उपलब्धिस्थानम् इति उच्यते। पुनः हृदयं कीदृशं भवति? कमलमिव भवति। अतः हृदय कमलं पुंडरीकं, यतोहि परमात्मनः उपवेशनस्य आसनं, विष्णोः परमात्मनः उपवेशनस्य आसनं किमस्ति? शयनस्य सर्पः, परन्तु उपवेशनस्य कमलं, लक्ष्मी देवाः। अतः इदानीमपि यदा वयं पूजां कुर्मः, यत्र पूजा समये भगवतः स्थापना क्रियते तत्र पूर्वं पुष्पाणि स्थाप्यन्ते। पुष्पाणाम् उपरि भगवन्तं स्थापयामः, अथवा अन्यूनं पर्णं स्थापयामः, पर्णस्य उपरि भगवन्तं स्थापयामः। तथैव एतस्मिन् पुरे नगरे एकम् आसनम् अस्ति। भगवान् कुत्र? भूम्याम् उपविशति वा? राजा कुत्र उपविशति? तस्य राजसिंहासनं भवति खलु। एतस्य राज्ञः राजसिंहासनं किमस्ति? हृत्पुण्डरीकम्, हृदये तदेव स्थानम्, अर्थात् पुण्डरीकं कमलमिति। मध्ये हृदय पुण्डरीकाकाशे आसीनम्, आसीनम् अर्थात् विराजमानं, तत्रैव विराजमानः अस्ति, आसीनः अस्ति, उपविष्टः अस्ति। बुद्धौ अभिव्यक्त विज्ञान प्रकाशम्। आसीनम् इत्युक्ते वयं तु द्रष्टुं न शक्नुमः, ऑपरेशन द्वारा हृदय निष्कासयितुं शक्नुमः। हृदये छिद्रम् अंगुष्ठ प्रमाणकं स्थानमपि तत्र दृश्यते, परन्तु तस्मिन् परमात्मा उपविष्टः तु न दृश्यते। हृदयं कमलमस्ति इति विचिन्त्य हृदयं हस्ते स्वीकृत्य निष्कास्य अनन्तरं परमात्मानं पश्यामः चेत् कुत्र दृश्यते? एवं न दृश्यते। परन्तु कथं दृश्यते? अत्र यदा परमात्मा तत्र अस्ति, तस्य अभिव्यक्तिः इति दर्शनीया चेत् कथम् अभिव्यक्तिः भवति? अभिव्यक्तेः लक्षणम् अत्र सूचयति। बुद्धौ अंतःकरणे किं भवति? अभिव्यक्त विज्ञान प्रकाशः अस्ति। विज्ञान प्रकाशः अभिव्यक्तः भवति। तस्मादेव विश्वस्य सर्वमपि ज्ञानं बोधः एतदस्ति एतद् नास्ति, गर्तः अस्ति अग्रे न गच्छतु, पतिष्यति, पतिष्यति चेत् आहतः भविष्यति, तथा न गच्छतु, तथा न करोतु, दृश्यते न दृश्यते, सम्यक् दृश्यते, उत्तमम् अनुत्तमम्, ग्रहीतव्यं न ग्रहीतव्यं, सर्वविध निर्णयः कुतः भवति? बुद्धिशक्ति द्वारा। अतः बुद्धिशक्ति रूपेण अभिव्यक्तः परमात्मा तदेव। अन्यथा मरणानन्तरमपि तत् हृदयं तु वर्तते, परन्तु आसनं रिक्तम्। अतः तस्मिन् सिंहासने राजा न वर्तते। राजा गतः, यथा नगरं त्यक्त्वा राजा निर्गच्छति, यदा राजा नगरं त्यजति तदा तस्मिन् सिंहासने कः उपविशति? बहुषु स्थानेषु वयं पश्यामः, महालयेषु उत्तमानि सिंहासनानि रचितानि भवन्ति पाषाणादिकानाम्। अतः यदा राजा मृतः अनन्तरं पाषाण निर्मितम् आसनं तत्रैव तिष्ठति। तद्वत् देहात् यदा राजा निर्गच्छति तदा तस्मिन् देहे हृदयं तत्रैव अस्ति, परन्तु तस्मिन् हृदये परमात्मा राजा आत्मा तत्र वामनः न वर्तते। अतः सः यदा वर्तते तदा एव बुद्धिप्रकाशं भवति। अतः विज्ञानप्रकाशं वामनं, वामनस्य विशेषणमस्ति विज्ञानप्रकाशं वामनम्। वामनः इत्युक्ते लघुरूपः। भगवान् विष्णुः वामनरूपेणेव बलिं प्रति गत्वा पादत्रये एव
संपूर्णं ब्रह्मांडं बलिमपि च सः स्वपादयोः मध्ये मापितवान् इत्युक्ते अयं वामनः एव सर्वत्र वर्तते, सर्वव्यापकः, ब्रह्मांडे सर्वत्र, पुनः अस्मानपि यथा बलिः बलिं मापितवान् तथैव प्रतिजनमपि सः तथैव अधिकृत्य तिष्ठति इत्युक्ते सः एव परमात्मा उपाधि दृष्ट्या यदा हृदयाकाश दृष्ट्या यदा पश्यामः तदा तस्य स्वरूपं लघु अस्ति। अतः लघु स्वरूप दृष्ट्या वामनः इति उच्यते। वामनम् अत्र वामनम् इत्युक्ते लघु स्वरूपम् इति न उच्यते। वामनं वामन इत्युक्ते लघु स्वरूपः इति न, वामनम् इत्युक्ते सः एव संभजनीयः। सम् अर्थात् सम्यक्, भजनीयः, भजनीयः इत्युक्ते सर्वमपि कार्यं, सेवा, भक्ति, आनयनं, दानं सर्वमपि तस्य कृते अस्ति। अतः संभजनीयः सः वामनः, तं संभजनीयम् अर्थात् तं प्रति, तं आत्मानं प्रति विश्वे, विश्वे अर्थात् सर्वे, सर्वे देवाः, देवाः नाम चक्षुरादयः प्राणाः इत्यादयः, सर्वेपि प्राणाः चक्षुरादयः एते सर्वेपि रूपादि विज्ञानं बलिम् अर्थात् बलिम् इत्युक्ते, बलि इत्युक्ते उपहारदानं, गिफ्ट, एकैकं वस्तु समर्पणम्, एकैकस्य वस्तुनः समर्पणम् इति। अतः बलिं वयं जानीमः, सामान्यतः अपि नियमः उच्यते रिक्तपाणिर्न गच्छेत् राजानं दैवतं गुरुम्। यदा कदापि राज्ञः समीपं गच्छति तर्हि उपहारं स्वीकृत्य गच्छतु। अतः इदानीं तु तादृशाः न भवन्ति। पूर्वं तु राज्य परंपरा आसीत्, इत्युक्ते एकैकं राज्यं तत्र एकैकः राजा भवति स्म। अतः यः कोऽपि नगरश्रेष्ठी व्यापारी अथवा अन्यः कोऽपि राजा तस्य प्रतिनिधि यदा द्रष्टुं गच्छति स्म तदा सेवकानां द्वारा सः एतत् सर्वं पात्रेषु आनयति स्म। यदि कृषकः गच्छति तर्हि किं नयति? फलं नयति, अथवा तस्य कृषि कार्ये यत् किमपि उत्पन्नं विशिष्टम् अन्नं तद्वा नयति। यस्य यत् कार्यं, कश्चन लौहकारः गच्छति तदा किं करोति? एकम् उत्तमं खड्गं सम्यक् निर्माय गत्वा उपहरति। एवं सर्वेषाम् उपहार प्रदानं भवति, किमपि किमपि तत्र दीयते, तदेव उच्यते बलिः। बलिम् उपाहरन्तः के? चक्षुरादयः प्राणाः एते सर्वे रूपादि विज्ञानम्, विज्ञानम् अर्थात् ज्ञानं, बोधः, रूपादि रूपम् अर्थात् चक्षुः रूपम् आत्मानं प्रति नयति। पश्यतु यत् सुन्दरं दृश्यमस्ति इति। आदिपदेन श्रोत्रं शब्दं नयति। द्विधा यथा गुप्तचरादयः भवन्ति, ते गत्वा वदन्ति अमुकः एवं चिन्तयन्नस्ति, अमुकस्य एवमस्ति, अमुकस्य एवमस्ति, सर्वं राज्ञः कर्णे वदति। एवं अन्ये सन्ति तर्हि ते ये गायकाः सन्ति उत्तमानि गीतानि गायन्ति, संगीतकाराः संगीतं श्रावयन्ति। एवं सर्वेपि स्वस्वगुणधर्मानुसारं बलिम् अर्थात् तद् विज्ञानम् अर्थात् विज्ञानमेव, तद् विज्ञानमेव
बलिः तदेव उपहारः अस्ति, उपहारः अस्ति। अतः उपहारम् बलिम् उपाहरन्तः उपाहरन्तः भवन्ति, यच्छन्तः भवन्ति इति। कथं यच्छन्ति इति दृष्टान्तद्वारा दर्शयति। विषः एव, विषः इत्युक्ते व्यापारी। यथा विषशब्दात् एव वैश्यः इति उच्यते। वैश्यः व्यापारी, एते सर्वे व्यापारिणः यथा उपहारं नयन्ति राजानम् उपासते तथा एते सर्वेपि देवाः चक्षुरादयः प्राणाः सर्वे राजानम् उपासते इत्युक्ते वामनम् उपासते इति। तादर्थ्येन अर्थात् तस्य कृते, तस्य अर्थे तादर्थ्ये, तादर्थ्येन तस्य कृते एव अनुपरत व्यापाराः भवन्ति इत्यर्थः। अर्थात् रतः इत्युक्ते संलग्नः, उपरतः इत्युक्ते असंलग्नः, न उपरतः इति अनुपरतः इत्युक्ते यः उपरतः नास्ति तर्हि किमस्ति, रतः अस्ति इत्युक्ते व्यापारे एव संलग्नाः भवन्ति। अतः तादर्थ्येन एव तस्य राज्ञः कृते यथा राज्यस्य कृते यथा नगरस्य कृते यथा नगरे विद्यमानाः सर्वे व्यापाररताः भवन्ति तथैव एतस्मिन् पुरे शरीरे देहे विद्यमानस्य वामनस्य कृते एतस्मिन् शरीरे देहे पुरे विद्यमानाः एते सर्वे, अर्थात् एते सर्वेपि देवाः नाम इन्द्रियादीनि सर्वाणि अपि प्राणादयः एते सर्वेपि तस्य कृते एव रताः भवन्ति, तस्य कृते एव संलग्नाः निरन्तरं व्यापारे सन्ति। यदर्थाः यत् प्रयुक्ताश्च सर्वे वायुकरण व्यापाराः। इदानीम् अत्र विवेचनं दर्शयति। वस्तुतः एते मंत्राः अस्माकं कृते मननरूपाः मंत्राः सन्ति। आत्मनः बोधः तु पूर्वम् उक्तः, आत्मनः ज्ञानं प्रदत्तम्। इदानीम् एकैकम् अंशम् अधिकृत्य मननं कारयति श्रुतिः। अतः इन्द्रियम् अधिकृत्य, देहम् अधिकृत्य, शरीरम् अधिकृत्य, अथवा नचिकेतसः प्रश्नः आसीत् खलु, येयं प्रेते विचिकित्सा मनुष्ये अस्ति इति एके नास्ति इति चैके इति आगतमासीत् खलु। येयं प्रेते विचिकित्सा इति आसीत् इति पूर्वम् एषा या विचिकित्सा प्रश्नमूलत्वेन उद्भाविता सा अपि निर्मूला, अर्थात् तस्य निर्मूलनं कर्तुम् इदानीम् एतत् सर्वं निर्दिशति। अर्थात् तेषां तस्य प्रश्नस्य एवं बहुविध उत्तराणि सन्ति, अथवा स्पष्टरूपेण अस्माभिः किं ज्ञातव्यम्, एतत् सर्वं मननम् अस्ति। श्रुतिः अत्र मननं कारयति एकैकम्। अतः यदर्थाः इत्युक्ते यत् प्रयुक्ताः, यदर्थाः एतस्य अर्थः अस्ति यत् प्रयुक्ताः, अर्थात् यस्य अर्थे इति यदर्थे, यस्य कृते एते सर्वे देवाः प्रयुक्ताः इत्युक्ते कार्ये संलग्नाः। के प्रयुक्ताः? वायुकरण, सर्वे वायुकरण व्यापाराः। वायु इत्यादि करणम् इत्युक्ते साधनं, सर्वमपि साधनम् अस्ति। किमर्थं? भोगार्थम्, आत्मना भोगाय इन्द्रियादीनि सर्वाणि, एतेषां सर्वेषां व्यापाराः यस्य कृते वर्तते सः पुनः इंद्रियादीनि, अर्थात स्थूलदेहः, सूक्ष्मदेहः, सूक्ष्मदेहे वर्तते, सूक्ष्मदेह कारणतः स्थूलदेह से प्रवृत्ति, सूक्ष्मदेहे आसीनः यः वामनः संभजनीयः आत्मा, तस्य कृते एतानि सर्वाणि बुद्धिः, मनः, इन्द्रियाणि, एतेषां सर्वेषां प्रवृत्ति वर्तते।
तेन किं स्पष्टं भवति? यस्य कृते प्रवृत्तिः अस्ति सः इति पृथक्। पुनः ये प्रवृत्ताः सन्ति ते पृथक् इति स्पष्टं भवति। तदेव अत्र वदति सः अन्यः सिद्धः इति वाक्यार्थः। एतस्य वाक्यस्य अर्थः कः भवत्? एतस्य मन्त्रस्य अर्थः किमस्ति? अत्र मननम् एतदेव निर्दिशति। इत्युक्ते यस्य कृते यस्य आत्मनः एतानि सर्वाणि इन्द्रियाणि निरन्तरं सेवायां सन्ति सः आत्मा एतेभ्यः पृथक् वर्तते। एतावत् विचिन्त्य वयम् इदानीं स्वात्मानं द्रष्टुं शक्नुमः। अहं देवेन्द्रियादिभ्यः पृथक् अस्मि उत नास्मि? पृथगेव अस्मि इति उक्तम्। एवं पुनः अग्रे अग्रिममन्त्रस्य प्रारम्भः भवति। तस्य मन्त्रस्य किञ्चित् वयम् अस्माकं दृष्ट्या संगतिं पश्यामः। तस्य वामनपुरुषस्य एषा महिमा यत् यदा शरीरं त्यक्त्वा गन्तुं सज्जः भवति तदा शरीरे मृत्योः लक्षणानि आरभ्यन्ते। इत्युक्ते डॉक्टर्स् अपि वदन्ति इदानीम् अमुकदिनानामेव अयम् अतिथिः, द्वित्रदिनाभ्यन्तरे गमिष्यति। रोगं दृष्ट्वा तु वैद्याः कदाचित् वर्षद्वयमेव आयुष्यम् इत्यादिकमपि वदन्ति रोगस्य परीक्षणं कृत्वा। परन्तु रोगः नास्ति चेदपि तस्य कृते अपि वक्तुं शक्यते। सामान्यतः गृहे वदन्ति, इत्युक्ते नासिकायाः पुरतः अङ्गुलिं स्थापयित्वा श्वसनं प्रचलति वा न प्रचलति, देहस्य औष्ण्यं सर्वं तत् दृष्ट्वा, अर्थात् औष्ण्यस्य इदानीं क्रमः अधः जायमानः अस्ति वा कथमस्ति इति सर्वं मन्दम् एवं विचार्य किं वदन्ति इत्युक्ते तानि यानि लक्षणानि सन्ति कानिचन लक्षणानि आरभ्यन्ते तदानीं तत्र विद्यमानाः जनाः तत् दृष्ट्वा तानि लक्षणानि दृष्ट्वा कथयन्ति यत् ऊर्ध्वश्वासः प्रचलति। ऊर्ध्वश्वासः प्रचलति इत्युक्ते इदानीं गन्तुं सिद्धः, प्राणाः गमिष्यन्ति इति तात्पर्यम्। अन्तिमदर्शनं कुर्वन्तु सर्वे, इदानीम् अन्तिमं पश्यन्तु। वक्तुं न शक्यते कदा प्राणाः निर्गमिष्यन्ति इति। पश्चात् किं वदन्ति? किञ्चित् कालानन्तरं सः तु गतः इति। केवलं मृत शरीरं दृश्यते। इदानीं गन्तुं सिद्धः, इदानीं गमिष्यति यदा उच्यते, पुनः गतः इति उच्यते, तदा ततः निर्गमनं केनापि अवलोकितं नावलोकितम्। इत्युक्ते तम् आत्मानम् एवं द्रष्टुं न शक्नुवन्ति। इदानीं श्वासः एव आत्मा अस्ति इति, श्वासः आत्मा नास्ति, परन्तु श्वासम् एव अन्तिमम् अवगन्तुं शक्नुमः। अतः श्वासं दृष्ट्वा वयं वदामः निर्गतः इति। अस्तु, केवलं मृतशरीरं भवति। मृतशरीरम् इत्युक्ते किमस्ति? मृत्तिका एव अस्ति, मृदेव अस्ति। यस्य आजीवनं पूजा क्रियते स्म, इदानीं तं शरीरं शीघ्रातिशीघ्रं गृहात् बहिः नेतव्यं, शीघ्रं समापनीयं, न चेत् दुर्गन्धि प्रसरेत्। तस्य संरक्षणस्य कृते उपायः करणीयः भवति। यदि किञ्चित् कालं स्थापनीयं चेत् आहत्य यस्य
आजीवनं पूजा क्रियते स्म, स्तुतिः क्रियते स्म, तत् इदानीं शीघ्रमेव निक्षेपणीयमिति भवति। कथमेवं संजातं? चेतनस्य सम्पर्कः गतः। स्थूलदेहेन सह सूक्ष्मदेहस्य सम्पर्कः यावदासीत् तावत् स्थूलदेहः चैतन्यवत् अर्थात् चैतन्यपूर्णः आसीत्। इदानीं सूक्ष्मदेहः गतः, तस्मात् स्थूलदेहस्य चैतन्यता गता। एवं विचारे सति अर्थात् चेतनस्य सम्पर्कः गतः इति विचारं कुर्मश्चेत् कथमपि अस्माकं स्वरूपभूतम् एतद् भवितुं नार्हति इति स्पष्टं भवति। यस्य देहस्य कृते किं किं न क्रियते, अनावश्यकं सर्वं क्रियते, तद् वस्तुतः अहं नास्मि। यदहमस्मि अहमस्मि इति कृत्वा जीवनं यापितं, तदहं नास्मि एव इति स्पष्टतया ज्ञायते। एतमेव अर्थम् इदानीं मननाय अग्रिमश्रुतिः अग्रे निर्दिशति। अत्र किंच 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 अर्थात् इतोपि मनन प्रक्रिया अस्ति। इतोपि तस्य आत्मनः विषय एव उच्यते, वामनपुरुषस्य विषय एव उच्यते। अस्य विश्वंसमानस्य अस्य विश्वंसमानस्य शरीरस्थस्य देहिनः शरीरस्थस्य देहिनः देहाद् विमुच्यमानस्य किमत्र परिशिष्यते। एतद्वै तत् अस्य विश्वंसमानस्य शरीरस्थस्य देहिनः विमुच्यमानस्य किमत्र परिशिष्यते। एतद्वै तत्। प्रायः सर्वाणि अपि पदानि स्वतन्त्राणि एव सन्ति। केवलं देहात् विमुच्यमानस्य किम् अत्र इति पदद्वयमस्ति। एतद्वै तत् पूर्वतः अस्ति। अन्वयक्रमं पश्यामः। अस्य शरीरस्थस्य, अस्य इति सर्वनामपदमस्ति, अर्थात् पूर्वोक्तस्य वामनस्य। अस्य शरीरस्थस्य विश्रंसमानस्य विमुच्यमानस्य देहात् विमुच्यमानस्य देहिनः अत्र किं परिशिष्यते इति पारिशेषिक न्यायः अस्ति। अर्थात् न किमपि परिशिष्यते। एतद्वै तत् इति अन्वयक्रमः। अस्य इत्युक्ते पूर्वोक्तस्य वामनस्य। अस्य इति वयं जानीमः, संज्ञा शब्दस्य उपयोगः पूर्वं भवति, अनन्तरं पुनः वारं वारं संज्ञा शब्दस्य उपयोगः न क्रियते। यतोहि करणप्रियता न भवति, तस्मात् वाक्यस्य सौन्दर्यं गच्छति। अतः पुनः तस्य उल्लेखाय सर्वनामपदस्य उपयोगः क्रियते। अर्थात् रामः आपणं गच्छति, तं वदतु अमुकानि वस्तूनि आनयेत्। सः यदा तत्र प्राप्नोति तदा माम् आह्वयतु, तेन सह अमुकं कार्यं सम्पादयतु।
अतः सः तं तेन तस्मै तस्मात् एतानि सर्वाणि यानि सर्वनामपदानि सन्ति तानि सर्वनामपदानि यदा उपयुज्यन्ते तदा तस्मात् अव्यवधानपूर्वकं पूर्वं तस्य उपयोगः कृतः भवति संज्ञापदस्य। अतः वामनमासीनम् इति आसीत् वामनः, अतः तस्य अस्य इति वदामः चेत् तस्य वामनस्य इत्युक्ते, अथवा अत्र यदुक्तमस्ति देहस्थस्य, देहस्थस्य वामनस्य, शरीरस्थस्य, शरीरस्थस्य अर्थात देहस्थस्य, विश्रंसमानस्य अर्थात अवश्रंसमानस्य, अथवा निर्गमनमानस्य, देहात् विमुच्यमानस्य इत्युक्ते शरीरात् गम्यमानस्य, देहिनः आत्मनः। अत्र इह किं परिशिष्यते, किम् अवशिष्यते, एतत् वै तत्, त्वया यत् पृष्टं तदेतदिति। एवं विशेषं भाष्यमन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामिन्। धन्यवाद स्वामी जी, धन्यवाद स्वामी। धन्यवाद स्वामिनः। धन्यवाद स्वामी जी।